नमस्कारं। मम नाम उन्नतिः। अद्य अहं भवद्भ्यः श्रीरामायणस्य विषये किञ्चित् वक्तुम् इच्छामि। रामायणं भारतस्य अतिप्राचीनम् अतिश्रेष्ठं च महाकाव्यम् अस्ति। अस्य रचयिता महर्षिः वाल्मीकिः इति प्रसिद्धः, स एव आदिकविः इति कथ्यते। एकदा महर्षिः वाल्मीकिः तमसा नदीतीरे स्नानाय गतवान्। तत्र सः एकं क्रौञ्चद्वयं दृष्टवान्। तयोः मध्ये एकः पक्षिः पञ्चिना हतः। एतद् दृष्ट्वा वाल्मीकिः करुणया पूर्णः अभवत्। तस्मात् तस्य मुखात् श्लोकः स्वतः निःस्सूतः। मा निषाद प्रतिष्ठाम त्वमगमः शाश्वतीः समः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम्। एषः एव प्रथमः श्लोकः अभवत्। अतः वाल्मीकिना प्रथमं काव्यं रचितं। रामायणं 6 काण्डेषु विभक्तम् अस्ति। बालकाण्डः, अयोध्याकाण्डः, अरण्यकाण्डः, किष्किन्धाकाण्डः, सुन्दरकाण्डः, युद्धकाण्डः च। बालकाण्डे रामस्य जन्म, विश्वामित्र आश्रमगमनं, तस्य बलविद्या अध्ययनं, जनकनन्दिनी सीतायाः विवाहः च वर्ण्यते। अयोध्याकाण्डे कैकेय्या वरप्राप्त्या रामस्य वनगमनं, दशरथस्य निधनं, भरतस्य राज्यत्यागः च। अरण्यकाण्डे रामः, सीता, लक्ष्मणः च वनवासे वसन्ति। रावणेन सीताहरणं कृतम्। किष्किन्धाकाण्डे रामसुग्रीवयोः मैत्री, बालीवधः, हनुमतः पराक्रमः च वर्ण्यते। सुन्दरकाण्डे हनुमता लङ्कायां सीतादर्शनम्, अशोकवाटिकायां सन्देशप्रदानं, लङ्कादहनं च। युद्धकाण्डे रामरावणयोः युद्धं, रावणवधः, सीतापरीक्षा, अयोध्याप्रत्यागमनं च। रामायणस्य मुख्यसन्देशः अस्ति यत् धर्मस्य पालनं, सत्यस्य अनुसरणं, कर्तव्यनिष्ठा तथा करुणा। रामः आदर्शपुरुषः आसीत्। सः आदर्शः पुत्रः, आदर्शः भ्राता, आदर्शः पतिः, आदर्शः राजा च आसीत्। सीता आदर्शपत्नी आसीत्। सा सदैव धर्ममार्गम् अनुसरति। लक्ष्मणः नित्यं भ्रातृसेवायां स्थितः। हनुमान् अद्भुतभक्तः, यो केवलं रामनाम हृदयेन धारयति। रामराज्ये सर्वे सुखिनः आसन्। तत्र न अन्यायः, न दुःखं, न क्लेशः। सर्वे धर्मे स्थिताः, सत्ये निहिताः। अतः अद्यपर्यन्तं रामराज्यम् इति आदर्शराज्यस्य प्रतीकं मन्यते। रामायणं केवलम् इतिहासः न, अपि तु जीवनस्य मार्गदर्शिका अस्ति। अस्मात् काव्यात् वयं शिक्षामः, सत्यं वद, धर्मं चर, सेवा कुरु, प्रेमं वह। एषा कथा अस्मान् सदा प्रेरयति यत् जीवने सत्य, श्रद्धा, कर्तव्य, सेवा तथा प्रेम एते सर्वे आवश्यकाः भवन्ति। अतः वयं